नमस्ते। सम्प्रति वार्ताः श्रूयन्ताम्। प्रवाचकः डॉक्टर मारार्जी। भारतीयराष्ट्रस्य नियन्त्रणे प्रवर्तमानस्य इरानस्थस्य चबहार् नौनिस्थानस्थस्य विषये कृतस्य उपरोधस्य शैथिल्यं प्रत्यावर्तयितुम् अमेरिका राष्ट्रपतिः श्री डोनाल्ड ट्रम्प निश्चिकाय। भारतीयराष्ट्रस्य मध्येष्यान् राष्ट्रां च मिथः व्यापारसम्बन्धं कर्तुम् एतत् नौनिस्थानम् अत्यन्तं प्राधान्यम् आवहति। एतदर्थं नौनिस्थानस्य स्थापने बहुकोटिरूप्यकाणि भारतीयसर्वकारः व्ययम् अकरोत् च। आगामिनि वारे अमेरिका सन्दर्शनवेलायां श्री नरेन्द्रमोदी डोनाल्ड ट्रम्प परस्पर सन्दर्शने एतद् विषयं गौरवरीत्या अवतरेत् इति मन्यते। धन्यवादः।